सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सः आसीत् ब्रिटिश् शासनकालः। ततः मुक्तिं प्राप्तुं सर्वत्र परमोत्साहः अवर्तत। तत्र जनाः सम्भूय आन्दोलनं कृत्वा शासकान् स्वमनोभावैः परिचाययितुं चेष्टावन्तः तिष्ठन्ति स्म। प्रायः इदम् आन्दोलनम् अहिंसकम् एव भवति स्म। क्वचिद् एव तत् हिंसकम् अपि भवति स्म। कदाचित् प्रवृत्ते हिंसके आन्दोलने कस्यचन उच्चाधिकारिणः मृत्युः सञ्जातः। अनेन रुष्टेन सर्वकारेण आन्दोलननेता निगृह्य न्यायालये उपस्थापितः। सः नेता नवयुवा आसीत्। न्यायप्रक्रिया चलन्ती अवर्तत। मध्ये एव काचित् आङ्ग्लयुवतिः झटिति प्रविश्य न्यायाधिपतिम् अनुमतिं याचितवती। अहम् अपराधिनं किञ्चित् प्रष्टुमिच्छामि, तदर्थम् अनुज्ञा देया इति। एषा किं प्रष्टुमिच्छेत् इति चिन्तयन् न्यायाधिपतिः तां याचनाम् अन्वमन्यत। ततः प्राप्तानुमतिः सा युवतिः अपराधिनम् अभिमुखीभूय पृष्टवती, अयि युवक, उच्चाधिकारिणः गोलकास्त्रप्रहारेण मारणस्य अनन्तरमपि तव भुशुण्ड्यां 3 गोलिकाः अवशिष्टाः आसन् एव। ताभिः मामपि प्रहृत्य त्वं पलायितुम् अशक्ष्यत्। परन्तु एतत् अकृत्वा त्वम् आत्मनः निग्रहः कथम् अकरोः इति। तदा सः शान्तमतिः नेता उत्तरं दत्तवान्, आर्ये भगिनी, वयं भारतीयाः स्मः। नार्याम् अस्त्रोत्थापनम् अस्माकं संस्कृतौ नास्ति। अतः एव मया भवती नैव प्रहृता। उच्चाधिकारिणः मारणस्य कारणतः तव मरणदण्डनं भवेत् इति त्वं जानीयाः एव। तथापि पलायनाय, आत्मनः हननाय वा किमर्थं त्वया प्रयासः न कृतः? पुनः अपृच्छत् सा युवतिः। अहं न्यायालये मम विचारान् सर्वेषां पुरतः उपस्थापयितुम् इच्छामि। अतः मया स्वयं बन्धनम् अङ्गीकृतं, सः धैर्येण अवदत्। तस्य अनेन उत्तरेण युवत्याः नेत्रे सजले अभूताम्। भावावेशेन तदीयः कण्ठः अपि अवरुद्धः। सा तं प्रति स्वकृतज्ञताम् अभिव्यञ्जितवती। अपि ज्ञायते अयं निगृहीतः जनः कः आसीत् इति? अयम् आसीत् क्रान्तिकारी ऊधमसिंहः। अस्मिन् सेनाधिकारिणः डायरस्य हननस्य आरोपः अवर्तत। युवत्याः प्रयासेन एव सः निगृहीतः आसीत्। ऊधमसिंहः जानाति स्म सा का इति। तथापि तस्यै कोपम् अकृत्वा ताम् अहनन् सः स्वसंस्कृत्यनुरूपम् एव पूर्वोक्तम् उत्तरं प्रस्तुतवान्।